नमः सर्वेभ्यः। अद्य मया सह उषालक्ष्मी महोदया अस्ति। सा प्रारम्भकक्षां समापितवती, इदानीं प्रगतिकक्षामपि कुर्वती अस्ति। सा वस्तुतः नेत्रवैद्या अस्ति, तथापि संस्कृते तस्याः आसक्तिः अस्ति। बहु सम्यक् संस्कृतेन सम्भाषणं करोति, वाक्यानि अतीव सम्यक्तया रचयति। अनन्तरं संस्कृते पद्यानि अपि रचितवती अस्ति। तत्सर्वं वयं पश्यामः इदानीं। नमस्ते उषालक्ष्मी महोदये। नमस्ते महोदये। भवती भवत्याः स्वपरिचयं करोतु। नमस्ते महोदये, नमस्ते सर्वेभ्यः। आरम्भात् पूर्वम् अहं किञ्चित् वक्तुम् इच्छामि। भवत्याः सर्वासु कक्षासु मम समीपे एकं पुस्तकम्, एका लेखनी आस्ताम्। इदानीं द्वौ अपि न स्तः। यदि मम कथने कश्चित् दोषः स्यात् तर्हि कृपया सर्वे मां क्षमयन्तु। अहम् आरम्भं करिष्यामि। मम नाम उषालक्ष्मी धनञ्जया। अहं बेङ्गलूर् नगरे वसामि। अहं नेत्रवैद्या अस्मि। अहं गृहिणी अस्मि। पूर्वम् अहं नेत्रचिकित्सालये वैद्या आसम्। विवाहानन्तरं विविधेभ्यः कारणेभ्यः महिलानाम् अध्ययनं, पुत्रयोः पालनं, शिक्षां च, पितृमातॄणां सेवा, गृहकार्यं, व्यावसायिकं कार्यं, मम कृते वैद्यकीयव्यावसायिकं कार्यम्, एतेषां सर्वेषां सम्यक् प्रकारेण सन्तुलनं कर्तुं किञ्चित् कठिनम् एव। अहमपि एतादृशीं परिस्थितिम् अपश्यम्। जीवनस्य प्रथमे अर्धे अहं सम्यक् प्रकारेण समं कर्तुम् अशक्नुवम्, किन्तु अधुना कुटुम्बाय, स्वचेष्टायै समयं दातुम् अहं सुनिश्चितवती। अतः अहं चिकित्सालयकार्यं त्यक्तवती। 2022 वर्षे मम पिता दिवङ्गतः। तदनन्तरं 2023 वर्षे अहं कार्यं त्यक्तवती। मम भर्ता मस्तिष्क मेरुदण्डशल्य चिकित्सकः अस्ति। सः चिकित्सायां नियोजितः अस्ति। मम 2 अपत्ये स्तः। एका पुत्री, तस्याः वयः 24 वर्षाणि अस्ति। सा वैद्यकीयशालायां स्नातक अध्ययनं समापितवती अस्ति। मम पुत्रः, तस्यः वयः 13 वर्षाणि अस्ति। सः 8म कक्षायां पठति। अभिनन्दनानि। भवत्याः पुत्री अपि इदानीं वैद्या अभवत् खलु? वैद्या समापितवती? स्नातक अध्ययनम् अभवत् महोदये। इदानीं स्नातकोत्तर अध्ययनार्थं सा प्रवेशपरीक्षाः तया लेखनीयाः। ओ अस्तु। भवती कथं संस्कृते भवत्याः आसक्तिः कथम् आगता? चिकित्सालयात् कार्यं परित्यज्य अहं स्वासु भिन्नभिन्नासु अभिरुचिषु च पुनः प्राणं स्थापयितुं, तेषां पुनरुत्थापनाय समयं दातुं च सुनिश्चितवती। मम प्रथमं कारणम् एतत् यत् अहं भारतीया अस्मि। संस्कृतं सर्वासां भाषाणां जननी अस्ति। भारतदेशस्य आधारभूता, प्राणभूता भाषा अस्ति। अतः संस्कृतस्य अध्ययनं, संस्कृते वक्तुं च न केवलं मम अधिकारः अस्ति, किन्तु मम दायित्वं, मम सौभाग्यम् अपि च। द्वितीयः हेतुः अस्ति यत् बाल्ये एव अहं भारतस्य संस्कृते, धर्मे च आकर्षिता आसम्। श्लोकानाम् उच्चारणं, संस्काराः, पुरोहितैः मन्त्रोच्चारणं सदा मां मोहयन्ति स्म। एतेषां सर्वेषाम् अर्थस्य ज्ञानं प्राप्तुं मम अन्तरङ्गे तीव्रं कुतूहलम् आसीत्। तेषु दिनेषु सङ्गणकयन्त्राणि, अन्तर्जालायाः व्यवस्थाः न आसन्। मम पितुः ध्वनिमुद्रिकायाः संस्था आसीत्। सः आध्यात्मिकः, धार्मिकः च व्यक्तिः आसीत्। मम भगिनीं, मां च सदा ध्वनिमुद्रिकाभिः श्लोकान् श्रोतुं, पुस्तकानि पठितुं प्रोत्साहयति स्म। आवयोः सर्वाणि कार्याणि भगवते समर्पयितुं शिक्षयति स्म। अहं तस्मात् बहु शिक्षिता। तृतीयं कारणम् एतत् यत् काव्येषु
अभिव्यक्तीनां भावनानां च गाम्भीर्यं केवलं संस्कृतभाषा एव सम्यक् प्रकारेण वहति। शब्दानां व्यक्तिशक्तिः, अर्थगौरवं, हृदयस्पर्शाः भावनाः, चित्ताकर्षकाणि विषयवस्तूनि, उपमाः, रूपकाणि केवलं संस्कृतभाषायाम् एव सम्यक् प्रकारेण प्रदर्शितानि भवन्ति। अहं प्रकृतिप्रेमी अस्मि, प्रकृति एव मम विचारणं मन्थनं करोति। काव्यरचना मम प्रियं विनोदकार्यम् अस्ति, तदेक कारणं। चतुर्थं कारणम् अस्ति सम्भाषणार्थं। केवलं पुस्तकानाम् अध्ययनस्य सर्वान् पाठान् कण्ठस्थान् करोमि चेत् अहं तान् सर्वान् स्मर्तुं न शक्नोमि। ततः परं यदि संवादस्य विषयः आगतः तदा मयि किञ्चित् रिक्ता शून्यता आसीत्। संस्कृते किमपि लिखेयं चेत् तत् कर्तुम् अहं किञ्चित् समर्था अभवम्, किन्तु सम्भाषणसमये मम आत्मविश्वासः नासीत् इति अहम् अनुभूतवती। तदर्थम् अहम् अवगतवती यत् पुनरावर्तन मात्रेण एव संस्कृतस्य अध्ययनेन, पठनेन, सम्भाषणेन एव भाषा शिक्षणम्, अध्ययनम्, अभ्यासः, अधिगमः च सुलभाः भवन्ति इति। भवती पूर्वं शिक्षितवती आसीत् वा संस्कृतं? पूर्वं संस्कृतभारत्याः 3 स्तरान् लिखितवती महोदय। तत्समये नवीन भट्ट आचार्य महोदय इति एकः उत्तमः प्राध्यापकः मम भर्ता, मम अपि च आवयोः मार्गदर्शकः आसीत्। अनेकाः यूट्यूब् वाहिन्यः अपश्यम्। भवत्याः अनेकाः यूट्यूब् वाहिनीभिः शिक्षाः दृष्टवती। व्योमा, अनुज वाल्मीकि महोदयस्य, वाणी रघुपति महोदयाः सङ्गणकद्वारेण यूट्यूब् शिक्षाः बहुधा दृष्टवती। बहु सम्यक् कालयापनम्। इत्युक्ते भवत्याः बहूनि कार्याणि सन्ति, तथापि एतदर्थम् अपि बहु समयं दत्त्वा बहु सम्यक्तया भवती समयस्य विनियोगं करोति। संस्कृतं शिक्षित्वा भवती किं किं प्रयोजनम् अनुभूतवती? प्रयोजनम् इत्युक्ते अहं स्वाभाविकतया वाक्यानि रचयितुं शक्नोमि, काव्यानि रचयितुं शक्नोमि, सम्भाषणे अभिवृद्धिं पश्यामि, सरलश्लोकस्य अर्थं ज्ञातुं शक्नोमि, अर्थं ज्ञात्वा श्लोकस्य स्मरणं सुगमं भवति। अर्थश्च स्मरणं च द्वयमपि अस्ति चेत् परं भक्त्या श्लोकोच्चारणं भवति। सत्यं। नो चेत् केवलम् अन्धविश्वासः इव भासते। अर्थं जानीमः चेत् तथा न भवति। मम कक्षायाः विषये भवती कथं ज्ञातवती? सम्भाषणे अभिवृद्धिं प्राप्तुं यथा अहम् उक्तवती, अनेकाः यूट्यूब् वाहिन्यः पश्यम्। तदा अहं भवत्याः अपि अनेकाः यूट्यूब् वाहिनी दृष्ट्वा भवतीं सम्पर्कं कृतवती। भवत्याः यूट्यूब् वाहिनी दृष्ट्वा एव मम भर्ता अहमपि सुधर्मा इति पत्रिकायाः ग्राहकौ अभवाव। भवत्याः छात्रा इदानीं सुधर्मा पत्रिकां पठति वा भवती? अधिकं न अवगतवती महोदय, किञ्चित् प्रयत्नं अवश्यं करोमि। ओ अस्तु अस्तु, तथा एव इत्युक्ते ज्ञानवृद्धिः भवति किञ्चित् किञ्चित्। प्रारम्भकक्षायाः अनुभवः कथम् आसीत्? भवत्याः प्रारम्भकक्षाः पाठ्यक्रमाः बहु सुव्यवस्थिताः आसन्। भवती सम्भाषणार्थं आत्मविश्वासम् उत्पादयितुं
क्रमेण विविधान् उपायान् योजितवती। प्रत्येकस्मिन् सप्ताहे व्याकरणानि, विभक्त्यः, कथाः, चित्रवर्णनं, शब्दवलिः एतानि सर्वाणि सम्मिलितानि भवन्ति स्म। एतेषु सर्वेषु भागेषु मध्ये परस्परं सम्बन्धाः अपि आसन्। कथायामपि पुनः पुनः प्रयुक्तानि वाक्यानि भवन्ति स्म, यैः स्वाभाविकतया नूतना शब्दाः मनसि स्थापिताः भवन्ति। उदाहरणार्थं स्वीकरोति, स्थापयति, पूरयति प्रायः सामान्याः शब्दाः भवन्ति, ये संवादेषु बहुधा उपयुज्यन्ते इति अहं ज्ञातवती। भवती बहु सुस्पष्टतया प्रतिपादनं कृतवती, अतः अहं सम्यक् अवगतवती। कक्षायामपि भवती अस्मान् सर्वान् प्रेरयति स्म यत् सक्रियं संवादं कुर्मः। यथाशक्यं दीर्घानि वाक्यानि, बहूनि वाक्यानि, सकलाः विभक्त्या प्रयुज्य वाक्यानि निर्मातुं प्रोत्साहितवती। भवत्याः गृह अभ्यासकार्याणि पत्राणि, गृहाभ्यासपत्राणि अपि बहु व्यापकाः, विस्तृताः आसन्। तेभ्यः कारणेभ्यः अस्माकं शब्दसम्पत्तिम् अपि वर्धयितुं शक्नुमः। भवत्याः 20 days challenge इति विषयेषु मध्ये अपि सर्वे विषयाः तथा व्यवस्थिताः आसन् यथा अस्मान् संवादे, दैनिकजीवनव्यवहारे सहायकाः स्युः। भवती सर्वाणि अभ्यासपत्राणि कृतवती वा? महोदय, सर्वाणि समग्राणि गृहाभ्यासपत्राणि समापयितुं किञ्चित् कठिनम् एव। परन्तु भवती बहु सम्यक् वाक्यानि रचितवती, दीर्घवाक्यानि। तेषु वाक्येषु यद्यत् भवती पठितवती तेषां सर्वेषां पदानाम् उपयोगं कृत्वा भवती विभक्तीनाम् उपयोगं कृत्वा कृतवती। तद् बहु सम्यक् आसीत्। अन्येभ्यः छात्रेभ्यः अपि बहु उपयोगकारी अभवत्। भवत्याः वाक्यानि श्रुत्वा तस्य अर्थावगमनमेव एकः अभ्यासः आसीत्। बहु सम्यक्। भवत्याः कक्षायामपि न केवलं भवत्याः संस्कृतं भाषा महोदय, अन्ये विविधेभ्यः अन्येभ्यः सहपाठिभ्यः अपि अहं ऐकस्य भाषा, दृढतयाः भाषा, उत्साहस्य भाषा अपि अवगतवती। तत् गणः सम्यक् भवति। गणे भाषाशिक्षणार्थं गणः अस्ति चेत् बहु सम्यक् भवति। यतः श्रवणात् अपि वयं बहु शिक्षामः। अतः कक्षां समाप्य संस्कृतभाषायाः कौशलं कथमस्ति इदानीं? प्रारम्भकक्षां समाप्य अहं उक्तवती महोदय, स्वाभाविकतया वाक्यानि रचयितुं शक्नोमि, काव्यानि रचयितुं शक्नोमि, सरलश्लोकस्य अर्थं ज्ञातुं शक्नोमि, सम्भाषणे अभिवृद्धिं पश्यामि। एतत् इदानीं प्रगतिकक्षामपि कुर्वती अस्ति। तस्य प्रभावः कथम् अस्ति भवत्याः भाषाकौशलस्य उपरि? अधिकं समीचीनम् इति अहम् अनुभवामि। इदानीम् एकं नाटकं पठति खलु भवती, तत् अवगन्तुं शक्नोति खलु? शब्दार्थम् अहं न ज्ञातवती चेत् भवत्याः आदेशानुसारप्रकारेण अहं learnsanskrit.cc इति जालस्थलस्य सम्पर्कम् उपयोगं कृतवती। तत् उपयोगं भवति। तस्य उपयोगं कृत्वा भवती नाटकम् अवगन्तुं शक्नोति इदानीम्? आम्। अनन्तरं बहवः संस्कृतं शिक्षितुम् आरभन्ते, परन्तु अन्यकारणात् ते पठनं मध्ये स्थगयन्ति। भवती तु बहु सम्यक् सर्वाः कक्षाः आगतवती खलु? एकां कक्षामपि एकस्यां कक्षायाम् अहम् अनुपस्थिता आसम् महोदय। प्रपरश्वः मम पुत्रस्य किञ्चित् कार्यक्रमः आसीत्, एकस्यां कक्षायाम् अहम् अनुपस्थिता आसम्। परन्तु बहु सर्वाः कक्षाः आगत्य अनन्तरं
सर्वासु कक्षासु सम्यक्तया वाक्यानि अपि भवती सिद्धं कृत्वा आगच्छति स्म। इदानीं सर्वेषां जीवने किमपि भवति, अतः मध्ये स्थगयन्ति। तादृशेभ्यः किमपि उपायं भवती दातुं शक्नोति वा भवत्याः स्व अनुभवेन? तत् एकैकस्य स्वाभिप्रायः, व्यक्तिगतः रुचिः, व्यक्तिगत विचारः, व्यक्तिगत अनुकूलता एव भवति। अहमपि आरम्भे अचिन्तयम्, यदा अहं सम्भाषणे सुस्पष्टतया कर्तुं शक्नोमि वा न वा, सर्वासु कक्षासु उपस्थिता भवितुं शक्नोमि वा न वा इति। किन्तु निरन्तरं प्रयत्नेन अहम् अवगतवती शनैः शनैः यत् संस्कृतस्य अध्ययनं कठिनं भवेत् या न भवेत्, किन्तु असम्भवं नास्ति। असम्भवः इत्यस्मिन् शब्दे एव सम्भवः शब्दः अन्तर्भूतः अस्ति। वयं तस्मिन् मार्गे एव अन्वेषणं कुर्याम। शिशुः अपि अनेक पतनानन्तरम् एव स्वयं पादभ्यां चलितुं शिक्षाम् आप्नोति। नदीनां निरन्तरैः प्रवाहैः एव शिलाः अपि भग्नाः जाताः। यत्किञ्चिदपि क्लेशः भवेत्, यदि अस्मासु पठनार्थं किमपि कार्यार्थं श्रद्धा अस्ति, तदा निष्ठा प्रचलति। निष्ठा अस्ति चेत् भक्ति जायते। एताभिः सह यत्न आकाङ्क्षा अपि अस्ति चेत् सिद्धिः सम्भवति। निरन्तरं प्रयत्नम् आवश्यकम् इति अहं चिन्तयामि। बहु सम्यक्। असम्भव इति शब्दे एव सम्भवः अस्ति। बहु सम्यक् अस्ति। अनन्तरं भवती पद्यानि रचितवती खलु? तानि सन्ति वा भवत्याः समीपे? बहु भवती पुस्तकम् अस्ति वा? भवती तत् पठितुं शक्नोति वा? सर्वेपि तत् श्रोतुं पठामि। कीदृशं नगरं, कुत्र प्रकृत्याः अद्भुतं सतत्वं, कुत्र ग्रामस्य माधुर्यं, कुत्र बालस्य हसनं, कुत्र कोयलस्य कूजनं, शाकासु फलासु च न सरसत्वं, यत्र पश्यतु जनसङ्कुलं, कदा प्राप्नोति गृहं, यत्र पश्यतु यातायातं, न भवति अतिथि सत्कारं, न मनुष्यस्य परोपकारस्य स्वरूपं, धनार्थम् एव किमर्थं धावनम्, अर्थात् एव मनुष्यतायाः अर्थः गच्छन्ति व्यर्थत्वं, कुत्र स्वच्छं वातावरणं, कुत्र नास्ति प्रदूषणम्, एतादृशं नगरस्य जीवनम् अहं स्वीकरोमि किमर्थम्? बहु सम्यक्। भवती कवयित्री अपि अस्ति पूर्वमेव, आङ्ग्लभाषायामपि बाल्ये अहम् आङ्ग्लभाषायां शताधिकानि काव्यानि लिखितवती महोदय। राष्ट्रीयस्तरे प्रतिभापत्राणि स्वीकृतवती। तत् आङ्ग्लभाषायाम् अस्ति। इदानीं भवत्याः कक्षायाः, भवती एव भवत्याः कक्षाभिः प्रेरणायाः वाहिनी भूत्वा, शिक्षोत्साह मार्गदर्शिका भूत्वा मम गूढविचारान् काव्यरचनायां पुनरुत्थापयितुं भवतीं सादरं नमः। भवत्याम् अस्ति अन्तः तत् कवित्वम् अस्ति। तत् बहु सर्वेषु तद् न भवति। केषुचिदेव सा प्रतिभा भवति। अन्यदपि एकं लिखितवती भवती, अन्यदेकं पद्यम् अहं स्मरामि। कस्य पूर्वम् अन्यदेकं लिखितवती खलु, स्मरति वा? भवत्याः कक्षानां समीपे अभवत् चेत् तदा अहं संस्कृतस्य भाषाणां काव्यानि लिखितुम् उत्साहिता अभवम्। तदा अहं सर्वेषां सहपाठिनां पक्षे कृतज्ञतया मम प्रथमं संस्कृतकाव्यं भवत्यै संस्कृते जनैः समर्पयितुम् ऐच्छम्। तदपि अस्ति चेत् कृपया पठतु, बहु सम्यक् आसीत्।
आरम्भस्य आरम्भः कुतः अन्तस्य अन्तः कुत्र यदा सर्वस्य आरम्भस्य अन्तः निश्चयः तदा सर्वस्य अन्तस्य नूतनः प्रारम्भः न संशयः संस्कृतम् इति भाषायाः जननीं सरस्वती इति ज्ञानस्य देवीं वयं स्मरामः इतः परं श्रद्धाभिः जयतु संस्कृतमाता जयतु देवी अहं बाल्ये श्लोकान् विहाय संस्कृतं न पठितवती अहं संस्कृतस्य व्याकरणानि शब्दान् अधिकानि न अवगतवती मम अज्ञानता दोषा कृपया क्षम्यताम् यतः मम उद्देशः अस्ति वयं कुर्मः संस्कृतायां प्रणामम् लघु जलबिन्दुभिः भविष्यति महासागराः नदीनां निरन्तरैः प्रवाहैः शिलाः भग्नाः जाताः हे ज्ञानस्य सागराः अस्माभ्यं भवन्तु प्रेरणायाः स्रोताः वयम् अपि भवद्भिः सह मिलेम निरन्तरस्य प्रयत्नस्य बिन्दवः भूत्वा बहु सम्यक् किमपि लिखितवती महोदय ज्ञानस्य सागरस्य उर्मिमाला भवति यत् अस्माकं छात्राणां विचाराः संस्कृतं प्रति उत्थापयति यथा भवती अस्मान् प्रदर्शयति सहनया अतः वयम् अपि भवतीं नमामः कृतज्ञतया धन्यवादः बहु हृदयस्पर्शी बहु सम्यक् भवती मम कक्षायाम् आसीत् इति मम बहु आनन्दः अभवत् भवत्या एवं पद्यानि श्रोतुमपि तत् यद्यपि वयं तथैव संस्कृतेन वदामः तथापि पद्यं शृण्मः चेत् एकः आनन्दः उत्पद्यते तदेव पद्यस्य वैशिष्ट्यं भवती द्वारा कति द्वित्राणि पद्यानि अहं श्रुतवती संस्कृते अन्ते भवती अन्यत् किमपि वक्तुम् इच्छति वा भवत्याः कक्षाः अस्माभ्यं सर्वेभ्यः एकं नूतनं प्रारम्भं यच्छन् महोदय सर्वैः सह मेलितुम् अध्ययनं कर्तुं मम कृते एकः अद्भुतः अवसरः आसीत् वयं सर्वे निरन्तरस्य प्रयत्नस्य बिन्दवः भूत्वा संस्कृतस्य अध्ययनं कृत्वा धन्याः भवामः इति अहं चिन्तयामि भवतीं मम धन्यवादाः सादरं नमः कृतज्ञतया अहं प्रकटयामि धन्यवादाः अहमपि भवती कृतज्ञतां प्रकटयितुम् इच्छामि अनन्तरम् अन्यः एकः विषयः सर्वेभ्यः वक्तव्यः उषा महोदया अपि तत् 20-day चैलेंज मध्ये सा अपि पुरस्कारं प्राप्तवती राजु महोदयः सर्वेभ्यः पुरस्कारं दत्तवान् 4 जनाः प्राप्तवन्तः तेषु उषा महोदया अपि प्राप्तवती बहु सम्यक् आसन् तस्याः लेखानि अहं तु बहु आनन्दम् अनुभूतवती पठित्वा दीर्घाः आसन् परन्तु बहु रोचकाः एकम् आनन्ददायकी घटना तत् स्मरामि भवत्याः गृहे एकः खगः नीडं रचितवान् तद्विषये वर्णनं कृतवती बहु सम्यक् आसीत् भवत्याः लेखान् पठित्वा अहं बहु आनन्दम् अनुभूतवती तत् सर्वेभ्यः वक्तुम् इच्छामि इदानीं सर्वे ज्ञातवन्तः स्युः भवत्याः वचनं श्रुत्वा भवती कथं वाक्यानि रचयति इति वैयाकरणदोषः भविष्यन्ति लघु लघु भवन्ति चिन्ता नास्ति परन्तु एवमेव अभ्यासं कृत्वा सम्यक् भवति तस्मात् कारणात् एव अहं यथा शक्यं दीर्घानि लेखितुं प्रयासं करिष्यामि तदा दोषान् अस्ति चेत् अहं तत् परिवर्तनं कर्तुं शक्नोमि सत्यं ये संस्कृतं शिक्षमाणाः सन्ति तेभ्यः अहम् एतत् उपायं वक्तुम् इच्छामि यत् उषा महोदया करोति स्म दीर्घानि वाक्यानि रचयति स्म तेषु वाक्येषु सर्वाणि वचनानि
सर्वाः विभक्ति। विभक्तयः तेषाम् उपयोगः भवति स्म। तथा भवन्तः अपि कुर्वन्ति चेत् उत्तमः अभ्यासः भवति। बहु सम्यक्, परन्तु अहम् एकैकवारमपि चिन्तयामि स्म, कथं भवती एवम् ऐडियास् उपायानि प्राप्नोति वाक्यानि रचयितुम् इति। बहु सम्यक् अपि आसन् वाक्यानि। बहु धन्यवादाः उषा महोदये, भवती समयं स्वीकृत्य एतत् छात्रालापमपि आगतवती। मम सौभाग्यं महोदय। ममापि महत् सौभाग्यमेव। बहु धन्यवादाः।